ध्येयं सदा परिभवाग्नमभीष्टदोहम् तीर्थास्पदं शिवविरिञ्चिनुतं शरण्यं भृत्यार्तिहं प्रणतपालभवाब्धिपूतं वन्दे महापुरुषते चरणारविन्दम्। श्रीमद्भागवत महापुराणम् प्रथमस्कन्ध अथ द्वादशोऽध्यायः। सौनक उवाच अश्वत्थाम्नो प्रशिष्टेन ब्रह्मशिष्णो ऋतेजसा उत्तरायः तु गर्व ईशेन जीवितः पुनः तस्य जन्म महाबुद्धे कर्माणि च महात्मन निधनं च यथैवासीत् सप्रेत्य गतवान् यथा तदिदं श्रोतुमिच्छामो गदितुं यदि मन्यसे ब्रूहि न श्रद्धानानां यस्य ज्ञानमदाच्छुकः। सूत उवाच अपिपलद्धर्मराज पितृवद्रञ्जयन् प्रजा निःस्पृहः सर्वकामेभ्यः कृष्णपादाब्जसेवया सम्पदा कृतवो लोका महिषी भ्रातरो मही जम्बुद्वीपाधिपत्यं च यशश्च त्रिदिवं गतम् किं ते कामासुरस्पार्हा मुकुन्द मनुषो द्विजाः आदिजर्भरमुनं राज्ञः चुरितस्य यथेतरे मातुर्गर्भगतो वीरः सतता भृगुनन्दन ददर्श पुरुषं कञ्चित् दह्यमानौ स्त्रीतेजसा अङ्गुष्टमात्रममलं स्फुरदपुरुटमौलिनम् अपि च दर्शनं श्यामं तडितवाससमच्युतम् श्रीमदीर्घचतुर्बाहुं तप्तकाञ्चनकुण्डलं क्षतजाक्षं गदापाणिम् आत्मनः सर्वतो दिशं परिभ्रमन्तमुल्काभं भ्रामयन्तं गदामोः अस्त्रतेजश्वगदया निहारमिव गोपतिः विधमन्तं शम्निकर्षे पर्येक्षतक इत्यशो विधूय तदमेयात्मा भगवान् धर्मगुप्तिः मीशतो दशमासस्य तत्रैवान्तर्देहैः ततः सर्वगुणोदरके सानुकूलग्रहोदहि जज्ञे वंशधरः पाण्डुर्भूय पाण्डुरिव वजसा तस्य प्रीतमनः राजा विप्रैः धर्म्य कृपादिवे जातकं कारयामाश वाचयित्वा च मङ्गलं हिरण्यं गामहिं ग्रामान् अस्त्य स्वान्त्रिपतिर्वरन् प्रातः स्पन्दं च विप्रेभ्य प्रजातीर्थे सतीर्भवद तमोच्चर ब्राह्मणास्तुष्टा राजानं प्रश्रयान्वितम् एष यास्मिन् प्रजातन्तौ पुरूणां पौरवर्षवा दैवेन प्रतिघातेन शुक्ले संस्थामुपेयुषि रातो वोन्नुग्रहार्थाय विष्णुना प्रभविष्णुना तस्मान्नाम्ना विष्णुराता इति लोके बृहत्सवा अविष्यति न सन्देहो महाभागवतो महान्। युधिष्ठिरोवाच अप्येष वंशान् राजर्षिन् पुण्यश्लोकान् महात्मनः अनुवर्तिताश्रित्यशसा साधुवादेन सत्तमाः ब्राह्मणा ऊचुः पार्थ प्रजापिता साक्तिक्ष्वाकुरिव मानवः ब्रह्मण्य सत्यसन्धश्च रामो दाशरथिर्यथा एष दाता शरण्यश्च यथा ह्यौषि नरः शिवे यशोभितनिता स्वानं दौष्यन्तिरिव यज्वनाम् धन्विनामग्रणीरेष तुल्यश्चार्जुनयोर्द्वयोः हुताश इव दुर्दर्शः समुद्र इव दुस्तरः मृगेन्द्र इव विक्रान्तो निषेभ्यो हिमवानिव तितिक्षुरवसुदेवासो सहिष्णुः पितराविव पितामह समसाम्ये प्रसादे गिरिशोपमः आश्रय सर्वभूतानां यथा देवो रमाश्रमः सर्वसद्गुणमाहात्म्ये एष कृष्णमनुप्रदः रन्तिदेव इवोदारो ययातिरिव धार्मिकः धृत्यावलिशमः कृष्णे प्रह्लाद इव सद्ग्रहः आहरतैषोष्मेधानां दत्तानां पर्युपासकः राजर्षीणां जनयिता शास्त्राच्युतपथगामिनां निग्रहीता कलिरीश भुवो धर्मस्य कारणात् तक्षकादात्मनो मृत्युं द्विजपुत्रोपसर्जितात् प्रपत्स्यतोपस्तृत्य मुक्तशृङ्गपदं हरे जिज्ञासितात्मया थाम्यो मुनिर्व्याससुतादसौ हित्वेदं नृपगङ्गायां यास्यत्यध्यागुतो भयम् इति राज्ञोपादिश्य विप्राजातककोविदा लब्धापचितयः सर्वे प्रतिजग्मुषुगान् गृहान् स एष लोके विख्यातः परीक्षत इति यत् प्रभो गर्भे दृष्टमनुध्यायन् परीक्षेत नरेष्विह स राजपुत्रोपवृते आसु शुक्ल इवोडुपः आपूर्यमाण पितृभिः काष्ठाभिरिव सोमहम् यक्षवाणो स्वमेधेन ज्ञाते द्रोहजिहासया राजा नवदधनो दत्या वन्यत्र गरदण्डयो तदभिप्रेतमालक्ष्य भ्रातरुचितचोदिता धनं प्रहेणमाजह्रुरुदीक्ष्यां दिशि भूरिशः
तेन संप्रत संभारो धर्मपुत्रो युधिष्ठिरः वाजिमेधैर्स्थिभिर्भीतो यज्ञे समयजद्धरिम् आहूतो भगवान् राज्ञा याजयित्वा विजनृपम् उवाच कतिचिन् मासं सुहृदां प्रियकाम्ये ततो राज्ञा धनुज्ञाता कृष्णाय स बन्धुभिः द्वारवतीं ब्रह्मन् सार्जुनो यदुर्वितः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीय उपाख्याने परीक्षित जन्माद्युतर्षो नाम द्वादशोऽध्यायः।